वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेषां स्वागतम्। अस्तु, वयम् अद्य किञ्चित् माहेश्वरसूत्राणाम् अभ्यासं कृत्वा तदनन्तरम् अग्रे शानच्विषये किञ्चित् पश्यामः। रीता महोदय, भवती एकवारं माहेश्वराणि सूत्राणि वदतु। आं महोदय। ऐ माहेश्वर सूत्राणि ऐ उन् ऋलुक ए ओं ऐ औच् हय वरट लन् यमङ्गणनं झभञ् घढधश् जब गडदश् खफ छ ठ थ छ ट त व कपै श श श स र हल् इति माहेश्वर सूत्राणि। माहेश्वरसूत्राणि उत्तमम् उत्तमं महोदय। लक्ष्मी महोदय, भवती अपि एकवारं पठतु कृपया। आं महोदय। माहेश्वरसूत्राणि आ इ उन् ऋ ऋक् ए औं ऐ औञ् हयवरट् लन् यमगणनं जभञ् घढधश् जबगडधश् खप छ ठ थ छ ठ थ कपै शश सर् हल् इति माहेश्वरसूत्राणि। इति माहेश्वरसूत्राणि। अत्र ऋ लृक् ल ल इति वक्तव्यं तदेव। अन्यत् सर्वं स्पष्टमासीत्। इदानीं हर्षा महोदये, कृपया अत्र एतावता अस्माभिः के प्रत्याहाराः दृष्टाः तान् वदतु, तत्र अन्तर्भूतान् वर्णान् अपि वदतु। हर्षा महोदय अस्ति वा? आम् अस्ति महोदय। प्रत्याहार इति अच् इति स्वर। अच् इत्युक्ते के वर्णाः? अच् इत्युक्ते स्वराः, सर्वे स्वराः। हल् इत्युक्ते सर्वे व्यञ्जनानि। एकनिमिषम्। ऐ उन् ऋ लृक् ए ओङ् ऐ औच् इति च पर्यन्तम् अ आरभ्य इच् पर्यन्तं सर्वे स्वराः, ह आरभ्य इल् पर्यन्तं सर्वे व्यञ्जनानि। इदानीम् अनुनासिकव्यञ्जनानां प्रत्याहारः कः? अनुनासिकाः इत्युक्ते के? ञम् वर्गपञ्चमाः। ञम् ञम् इति प्रत्याहारे वर्गपञ्चमाः अथवा अनुनासिकानां ग्रहणं भवेत्। उत्तमं। राजश्री महोदय, भवती इदानीं मृदुव्यञ्जनानां प्रत्याहारः कः? नमस्ते महोदय। नमस्ते। मृदुव्यञ्जनानां हयवरट् लण् यमगणनं झबै घडदश् झबगडदश्। तो हश् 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 इति प्रत्याहारे सर्वे मृदुव्यञ्जनानि सन्ति। मृदुव्यञ्जनानि इत्युक्ते के? वर्ग तृतीयः चतुर्थः पञ्चमः हयवरल। हयवरल। उत्तमम्। इदानीं कर्कशव्यञ्जनानां प्रत्याहारः कः? ख फ छ ठ थ छ ठ थ
कपै शशसर् न कर्कषव्यञ्जनानि कप छटत छटत कपै Can you hear? श्रूयते वा? In between there was no. ओ ओके इदानीं श्रूयते खलु? कप छटत छटत कपै एतानि कर्कषव्यञ्जनानि. शशसर् I don't think it is. No. तदपि कर्कषव्यञ्जनमेव. Oh. खर् इति प्रत्याहारे खप छटथ छटत कपै शशसर् इति सर्वेषां ग्रहणमपि भवेत्. सो मृदुव्यञ्जनानि विहाय अन्ये व्यञ्जनानि सर्वाणि अपि कर्कषव्यञ्जनानि एव. सो खर् इति प्रत्याहारे कर्कषव्यञ्जनानां समाहारः भवति. उत्तमम्. इदानीं प्रशान्त् महोदय स्वराः मृदुव्यञ्जनानि तेषां ग्रहणं कुत्र भवति? स्वराः सर्वे स्वराः मृदुव्यञ्जनानि सर्वाणि मृदुव्यञ्जनानि तेषां ग्रहणं केन प्रत्याहारेण भवति? स्वर अ आ इ ई उ ऊ रि ऐ. सर्वे स्वराणां प्रत्याहारः कः? आ इ स्वराणां प्रत्याहारः. प्रत्याहार फॉर स्वर all swaras. So अ आरभ्य इच् पर्यन्तं सर्वे स्वराः अन्तर्भूताः भवन्ति. सो अच् इति प्रत्याहारेण सर्वेषां स्वराणां ग्रहणं भवति. मृदुव्यञ्जनानां प्रत्याहारः कः? हश्. हश्. इदानीं द्वयोः मेलनेन किं भवति? स्वराणां मृदुव्यञ्जनानां. I don't remember the name. Sorry. अत्र पश्यतु अ आरभ्य इच् पर्यन्तं स्वराः, ह आरभ्य इष् पर्यन्तं मृदुव्यञ्जनानि. सो अ आरभ्य इष् पर्यन्तं स्वराः मृदुव्यञ्जनानां समाहारः. सो अश् इति प्रत्याहारे सर्वेषां स्वराणां तादृशं सर्वेषां मृदुव्यञ्जनानां भागं भवति. सो सर्वाणां वर्णानां ग्रहणं कुत्र भवति? All varnas. Ashwin, as you told. अश् इत्युक्ते अत्र स्वराः मृदुव्यञ्जनानि सन्ति. अत्र अन्ये कर्कषव्यञ्जनानि एव सन्ति. तेषामपि ग्रहणं कुत्र भवति? अल्. So if you say अल् अ आरभ्य इल् पर्यन्तं सर्वेषां वर्णानां ग्रहणं भवति. सो अच् इत्युक्ते स्वराः, हल् इत्युक्ते व्यञ्जनानि. सो अल् इत्युक्ते स्वरव्यञ्जनयोः समाहारः भवति. अवगतं वा? One thing, like sometimes you have used for something that it is used where, like that concept I haven't understood yet. Which one? Like as you said, I don't even remember exactly what was it, but you said like if you remember this Maheshwar Sutrani, you can tell like which one are used. That is why, that is what, if you are able to remember this 14 sutras, whatever combination we ask, we can identify easily. So achi ityukte ai unaruluk evong ayauch तादृशं स्मर्तुं सुलभं भवति. एतेषां कण्ठस्थीकरणं भवेत् चेत् सुलभः भवति. इदानीम् अखिला महोदय, जष्ट्वसन्धौ कस्य प्रत्याहारस्य प्रयोगः भवति? अखिला महोदय अस्ति वा? म्यूट् मध्ये अस्ति वा? जष्ट्वसन्धौ कस्य प्रत्याहारस्य प्रयोगः भवति? जश् इति एव इति अपि एकः प्रत्याहारः खलु? न श्रूयते.
I think there is some internet problem Mahoday. I'll get back to you later. Rita Mahoday, bhavati vadatu. जष्ट्व सन्धौ कः कस्य प्रत्याहारस्य प्रयोगः भवति? स्वरः अथवा मृदुव्यञ्जनानि. सो हश् इति. हश्. उत्तमं. तत्र कः आदेशः भवति? तत्र पूर्ववर्णे यत् वर्गीयव्यञ्जनम् अस्ति तत्र तृतीयव्यञ्जनस्य आदेशः. तृतीयवर्गस्य प्रत्याहारः कः? तृतीयवर्णे के वर्णाः सन्ति? ज ब ग ड दश्. अत्र प्रत्याहारः कः? जश्. जश्. सो अश् इति भवत्या उक्तं तद् उत्तममेव. अश् इति परवर्णस्य स्थाने अश् स्वराः मृदुव्यञ्जनानि सन्ति चेत् आदेशः कः भवति? जश्. जश् आदेशः. ज ब ग ड द दश् इति वर्गतृतीयानां ग्रहणं जबगडदश् जश् इति प्रत्याहारेण भवति. इदानीं तदनन्तरं. But here, how will we know that this is the one? Because जश् ज आरभ्य इष् पर्यन्तं ये वर्णाः सन्ति तेषां ग्रहणं. So जश् इत्युक्ते ज, wherever if you see j, it is here only and it ends with ish. So ज आरभ्य इष् पर्यन्तं ज ब ग ड द एव वर्गतृतीयाः. तृतीयः स्तम्भः. तृतीयस्तम्भस्य then वर्णाः. g comes, ch, then j comes. So all counting third stambha, we will get j, b, g, d, dash. Yes, satyam. Pa, pha, b, ch, j, then k, kh, g, t, th, d, t, th, d, and sh. श. सर्वेषां ग्रहणम् अत्र भवति. अन्यत्. So, Mahodaya, so just does that mean the Purva Varna is Jai? Purva Varna is Jai. Jai. Jai इत्युक्ते के वर्णाः? That's what. Kaka gagana cha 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 na ta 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 na ta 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 na pha pha ba ba ma. So अत्र यम विहाय. किं विहाय? यम विहाय अनुनासिका विहाय न्यम विहाय. So for this Purva Varna we can't say anything. Jal is correct because the sutra itself says jalam jashonte. The sutra itself, the sutra for jashtva sandhi is jalam jashonte. So jal iti pratyahare ke varnaha santi? J, jaba, jamai, gadadhash, jabagadadash, kapa, chatata, chatatau, kapai, shashasar, hal. इति सर्वेषां ग्रहणं भवति किन्तु केषाञ्चनानां वर्णानां सम्भवः नैव भवति. इत्युक्ते अत्र न्यमगणनं विहाय वर्गीयव्यञ्जनानि, तदनन्तरं श इत्यस्य प्रयोगः अस्ति एव. स and स their प्रयोगः नैव सम्भवति. So the sutra for jashtva sandhi is jhalam jashonte. But ha is also not there, Mahodaya. Putra. Ha. Yesham grahanam na bhavati. So Panini Maharshi has made it in such a way that he has included all this. But some varnas are not, tesham prayogaha na sambhavati. Iti eva ashayah. So some don't have the possibility of coming. Or sometimes samvada sandhi may happen. So though it is broadly included as jal, only varga pratama dvitiya tritiya chaturtaha, then sha, their usage is common. Iti eva ashayah. So jal iti api ekaha pratyaharaha. Anantaram kopi jananti va anya pratyaharaha swaraha mruduvinjanani. Sa tu yam anunasikaha. Then yai iti ekam pratyaharam drishtavantah खलु. Yai इत्युक्ते महोदय सूत्रं दर्शयतु. एकनिमिषं. That is what I am also searching. I have one confusion here in this Parasvarna Sandhi. Which one Mahodaya? Which sandhi? Parasvarna Sandhi. Like I'm still not very clear. Like
like this, I was reading yesterday, like for example, Patanam Kuru. Like in some, it is like Patanam Kuru, and then you write Yes, it also is optional. Patanam. Sandhis are always optional when it is at the end of the word. Patanam kuru ityatra patanam iti ekam padam. Kuru iti ekam padam. Atra vikalpena bhavati ataha patanam kuru iti dve api shuddhani rupani eva. Then there is this Ankaha, but then there was no choice. Still not clear. Like I'm still not clear. Ankaha ityukte pada madhye asti. What is the difference between anka and patanam kuru? What is the difference you see? Anka ityukte ekameva padam kalu. Like Anka, there is nothing. Plus ka is a word. Yes. Is not a word. Ka is also not a word. So yatra pada madhye bhavati. Ataha atra nityam bhavati. Agre vayam patamaha. Ha. Yai iti pratyahare ke varnaha santi. Ka vadati. Harsha Magadhe bhavati vadati. Yavarat lan nyamagananam jabai gadadash jabagadash khafa cha tha tha cha ta tau kapai. Uttamam. So atra ha vihaya shasha sa vihaya anye varnanam grahanam yai iti pratyaharena bhavati. So in parasavarana sandhi, the paravarana can be anything from vargiya vyanjana or yavala. So yavala shashasa. So this yai comes in anuswara sandhi kalu. Anuswara sandhi. Tatra shashasa iti etesham api prayogaha bhavati. So yai ityukte ya atra panchama sutrat ya arabhya dwadasha sutra paryantam gacchati. So atra ke varnaha santi ityukte sha sha sa ha. Etesham chaturunam grahanam na bhavati. Anyesham In which sandhi is this yai used? Anunasika, anuswara, kshamyatam. Ekanimisham pradashyami. So where is that? Parasavarana sandhi vishay api asti. Where else we saw that? Chal. Oh, yai iti parasavarana sandhi eva. Jal iti anuswara sandhi. Parasavarana sandhi vishay yai asti. So yavala atra shashasa ityasya prayogaha na bhavati. What is jhal? I am getting confused. Jhal ityukte 1, 2, 3, 4. Ekanimisham pradashyami. Jhal jaba ghadada jaba gadada khapa chatatha chatatha kapa shashasa ha iti sarvesham grahanam api jhal iti pratyahare bhavati. So pradhana ritya vargiya vyanjanaha anunasikan vihaya. So for which sandhi is this jhal? Jastva sandhi. Jhal, it comes in Jastvam as well as in Anuswara sandhi. Anuswara sandhi vishay api asti. Can you show Anuswara sandhi once? So pada madhye asti chet atra jhal. Pada madhye nakaraha makarat param jhal asti chet tatra anuswaraha bhavati. Nakara makarayoho anuswaraha bhavati. So idanim etavat paryantam asmabihi ach hal hash ash al then jash nyam jhal hash khar yai ete drishtaha. So pratidinam ekavaram patantu. So manasi tishtati tadanantaram sulabharitya manasi agacchati ye varnaha santi iti. Actually we need not worry about jhal in Jastva sandhi, because whatever we studied in the sutra sagita sandhi we will do later. Idanim arambastare tad na avashyakam. So when we do sutra sagita sandhi, we have to unlearn a lot of things and then relearn. That is what it happens. So at that time we worry about that.
इदानीं प्रसिद्धानां प्रत्याहाराणाम् अवगमनम् आवश्यकं, तद् पर्याप्तम्। अस्तु, वयम् अग्रे गच्छामः। एकवारं सन्धिनियमान् उक्त्वा तदनन्तरम् अग्रे गच्छामः। हर्षा महोदय, भवती एव वदतु जश्वसन्धेः नियमान्। ओके, जस्वसन्धे पूर्ववर्णः अनुनासिकवर्ण विहाय वर्गीयव्यञ्जनानि अस्ति चेत् परवर्णे स्वरा व मृदुव्यञ्जनम् अस्ति चेत् आदेशः जस् मीन्स् तत्तत् पूर्ववर्णस्य वर्गीयव्यञ्जनस्य तृतीयवर्ग आदेशः भवति। उत्तमम्। शकारस्थाने डकार आदेशः भवति। उत्तमम्। इदानीं लक्ष्मी महोदय, श्चुत्वसन्धेः नियमान् वदतु। आं महोदय। पूर्ववर्णः पूर्णवर्णः वा परवर्णः स याथु योगे श याथु सम्बन्धः भवति चेत् आदेशः श याचु भवति। अपवादः श अधिकं तु तवर्ग ष्टुत्वं न भवति। उत्तमम्। सकार तकारयोः शकार चकारयोः मेलनेन शकार च वर्गस्य आदेशः भवति क्रमशः। उत्तमम्। इदानीं राजश्री महोदय, ष्टुत्वसन्धेः नियमं वदतु। ष्टुत्वसन्धेः नियमः पूर्वपरवर्णः स अथवा स तु पूर्वपरवर्णस्य स्थाने श टु एतानि वर्णानि अस्ति चेत् श टु आदेशः भवति। उत्तमम्। सकार तकारयोः शकार टकारयोः सम्बन्धेन शकार टकारस्य आदेशः भवति। अपवादः टकारः तु श तवर्गात् अनन्तरं शकारः अस्ति चेत् ष्टुत्वं न भवति। अस्तु। द्वितीयः अपवादः तवर्गात् परं स तु अस्ति चेत् अपि ष्टुत्वं न भवति। अत्र नामनवति नगरिन् अस्ति चेत् तद् अपवादस्य अपवादः भवति। उत्तमम्। इदानीम् अखिला महोदय, अनुनासिकसन्धेः नियमान् वदतु। श्रूयते वा महोदय? श्रूयते। पूर्ववर्णः अनुनासिक, ओके, पदान्ते वर्गीयव्यञ्जनानि परवर्णः अनुनासिकवर्णः, basically the fifth stem. If it is there, then adeshaha will be the purva varnasya panchama varnah adeshah bhavati. उत्तमम्। पञ्चमवर्णः वर्गीयव्यञ्जनात् परम् अनुनासिक वर्णानि सन्ति चेत् तद्वर्गस्य पञ्चमवर्णः आदेशः भवति। कदा नित्यं भवति, कदा विकल्पेन भवति? पदान्ते यत्किमपि सन्धिः पदान्ते अस्ति चेत् विकल्पेन भवति। प्रत्यय अनुनासिके परे इत्युक्ते मय मात्रं मतु प्रत्यय नित्यं भवति। नित्यं भवति। किमर्थम् इत्युक्ते अत्र प्रकृतिप्रत्ययभावः इत्युक्ते पदमध्ये इति आशयः। यत्र कुत्र प्रत्ययः इति आगच्छति तत्र अवगच्छन्तु, तत्र पद फार्मेशन् इत्यस्मिन् प्रासेस् मध्ये तदस्ति इति चिन्तयन्तु। आं महोदय। प्रीता महोदय, कृपया परसवर्णसन्धेः नियमान् वदतु। तत्र ततः पूर्वम् अनुस्वारसन्धिम् उक्त्वा तदनन्तरम् अत्र आगच्छतु। अनुस्वारसन्धि पदान्ते मकारः अस्ति चेत् परवर्णे यदा स्वरः आगच्छति अनुस्वारस्य स्थाने मकारः भवति। अनुस्वारस्य स्थाने वा? पूर्ववर्णः मकारः,
परवर्णः हल् इत्युक्ते मकारस्य अनुस्वारः भवति। आम्, मकारस्य अनुस्वारः भवति। परवर्णे स्वरः अस्ति चेत् अनुस्वारः एव तिष्ठति। मकारः एव मकारः एव तादृशम् अस्ति। अन्ते अस्ति चेत् पदान्ते अन्ते अस्ति चेत् अपि मकारः तादृशमेव तिष्ठति। द्वितीयः नियमः पदमध्ये नकारः अथवा मकारः अस्ति चेत् परवर्णे झल् इति प्रत्याहारः अस्ति चेत् अथवा श स ह अस्ति चेत् वर्गीयव्यञ्जनानि प्लस् श। आम्, वर्गीयव्यञ्जनानि प्रथमः द्वितीयः तृतीयः चतुर्थः स्तम्भः अथवा श स स दृश्यते। सन्धिकार्यं पश्चात् नकारस्य मकारस्य स्थाने अनुस्वारः। उत्तमम्। नकारमकारयोः अनुस्वारादेशः भवति झल् परे, झलि परे। उत्तमम्। प्रशान्त् महोदय, परसवर्णसन्धेः नियमं वदतु। म्यूट् मध्ये अस्ति महोदय। पूर्ववर्णः अनुस्वारः, परवर्णः यय and वर्गीयव्यञ्जनं वर्गीयव्यञ्जनानि प्लस् यवलाः। यवल प्लस् अधिकं यवल आदेशः भवति। अनुस्वारः अस्ति। अनुस्वारस्य स्थाने वर्गपञ्चमानाम् आदेशः भवति। तत्तत् वर्गस्य पञ्चमः। परवर्णस्य सवर्णाः आदेशाः भवन्ति। यवलानां तु अनुनासिकयवलानाम् आदेशः भवति। अत्र यै इति प्रत्याहारे अन्ये वर्णाः अपि सन्ति, किन्तु अत्र सम्भवः न भवति। सो यै इति प्रत्याहारे अत्र ह श ष स इत्येषामपि ग्रहणं भवति, किन्तु अनुस्वारात् परं तेषां सम्भवः न भवति इति एव विषयम्। So we don't find examples for that. So सुलभरीत्या अवगमनीयं चेत् अनुस्वारात् परं वर्गीयव्यञ्जनानि अथवा यवल अस्ति चेत् तत्तत् वर्गस्य पञ्चमवर्णः आदेशः भवति। यवलानां कृते यवल इति अनुनासिकयवलानाम् आदेशः भवति। स्पष्टं वा? एतत् पदमध्ये अस्ति चेत् नित्यं, पदान्ते अस्ति चेत् विकल्पेन रूपद्वयं भवति, सम्भवति। अवगतं वा? आं महोदय। इदानीं द्वितीयं नियमं वदतु। तत्र त थ द ध अधिकं ल भवति। न अधिकं ल भवति। अत्र तकारात् परं लकारः तस्मिन् विषये पदान्ते एव भवति, पदमध्ये नैव सम्भवति। अस्तु, इदानीं वयं किञ्चित् क्षम्यताम्, एकः संशयः अस्ति। परसवर्णसन्धि अहं चिन्तयामि पूर्ववर्णः अनुस्वारः, परवर्णः पञ्चमः वर्ण विहाय अथवा पञ्चमः वर्ण सहितः एव। But that operation, that chance will be very less. Okay. But it is included also. So we should write. Yeah, tadapi asti, kintu prayogah, because the option for getting anunasikas at the end, the beginning of a word is very rare. Paravarnasya arambah anunasikah asti chet, mostly you will see na and ma. Na and ma. These three you won't see. The nga, nya, n. तेषां पदस्य आरम्भसमये तेषां सम्भवः विरलः एव. So but you can see न, नगरः, नगरी तादृशं, something like म. बहवः उदाहरणानि नकारमकारस्य भवन्ति, अन्यविषये नास्ति, विरलाः।
अस्तु महोदय, धन्यवादः। अस्तु। इदानीं शाणच् विषये किञ्चित् पश्यामः। हर्षानुवदे कृपया शत्रन्तं विषये, शत्रन्तम् इत्युक्ते किम् इति वदतु। ओके, कर्तरि प्रयोगे परस्मैपदी शत्रन्त्र कर्तरि प्रयोग परस्मैपदी रूपाणि उपयुज्यते। पुल्लिङ्गे प्रथम पुरुष बहुवचन रूपाणि स्वीकृत्य तस्मात् ति त्यज्यते, then that will be the prathama ekvachanam pullinga rupam, we get it. So example, pathanti बहुवचन रूपाणि पठन्ति अस्ति चेत् if ति त्यज्यते then पठन् इति अस्ति. So पठन् is प्रथम विभक्ति एकवचन रूपम् अस्ति। उत्तमं। पुल्लिङ्गस्य प्रथम एकवचन रूपम् अस्ति पठन्, तस्य प्रातिपदिकं किम्? पठत्। प्रातिपदिकं। स्त्रीलिङ्गस्य प्रातिपदिकं किम्? स्त्रीलिङ्गस्य प्रातिपदिकं पठन्ति। इकारान्त शब्दः। उत्तमं। नदीवत्। सो शत्रु प्रत्ययः इत्युक्ते एकः प्रत्ययः, तस्य योजनेन कृदन्ताः, वयं कृदन्तं प्राप्नुमः। धातोः अनन्तरं शत्रुप्रत्ययस्य योजनेन कृदन्तस्य रूपं सम्भवति। एतद् वर्तमानकालार्थे इत्युक्ते क्रियायाः आरम्भः जातः किन्तु समाप्तं न जातम् इत्यस्मिन् विषये वर्तमानकालं सूचयितुं शत्रुप्रत्ययस्य प्रयोगः भवति। इदानीं शाणच् प्रत्ययः कदा? आत्मनेपदी धातुभ्यः we use शाणच्, whereas परस्मैपदी धातुभ्यः we use शत्रुप्रत्यय. So शत्रुप्रत्यये नकारः कुत्र योजनीयः, कुत्र न योजनीयः? लक्ष्मी महोदय कृपया वदतु। शत्रुप्रत्यये महोदय? शत्रुप्रत्यये ती पठति। कुत्र नकारस्य अवसरः कुत्र भवति? प्रथमं पुल्लिङ्गे भवति वा, स्त्रीलिङ्गे भवति वा, अथवा स्त्रीलिङ्गे भवति? स्त्रीलिङ्गे भवति। उत्तमं। स्त्रीलिङ्गे कदा वयं निर्णयं कुर्मः? ती पूर्वं यदि ह्रस्व अकारः अस्ति तदा नकारः भवति। उदाहरणं पठन्ति is the bahuvachana form of latlakara. So before पठन्ति तत्र एकवचनमेव द्रष्टव्यं, न तु बहुवचनं। किमर्थं? पठन्ति इत्युक्ते तीतः पूर्वं नकारः अस्ति, पठति इत्यत्र एव तीतः पूर्वम् अकारः अस्ति। वर्तमानकालस्य एकवचनं स्वीकर्तव्यम्। ओके, सो पठति तो तत्र पठन्ति आगच्छति, ती पूर्वम् अकारः ह्रस्व अकारः आगच्छति। अकार नास्ति बन्धु, अतः तीतः पूर्वम् अकारः अस्ति। सो शत्रन्तरूपे पठन्ति इति नकारः श्रूयते स्त्रीलिङ्गरूपे। अवगतं वा? आम् महोदय। इदानीं नकारः नास्ति इत्यस्य तत्र एकम् उदाहरणं वदतु। करोति। करोति ओ आगच्छति, तो कुर्वन्ति। कुर्वन्ति बहुवचन, सारी, कुर्वन् इस् पुल्लिङ्ग, कुर्वन् स्त्रीलिङ्ग
कुर्वती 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 इति रूपं कुर्वती इति रूपम् आगच्छति अवगतं वा आं महोदय हा एकनिमिषम् सो तीतः पूर्वं शत्रन्तविषये एतत् विषयं सो नकारस्य आगमः स्त्रीलिङ्गविषये अस्ति वा नास्ति वा इति निर्णयं कर्तुम् एकः सुलभः मार्गः अस्ति लट्लकारस्य प्रथमपुरुष एकवचनरूपं स्वीकुर्वन्तु पठति करोति तत्र तीतः पूर्वम् अकारः ह्रस्वकारः अस्ति चेत् नकारः करणीयः नास्ति चेत् नकारः नास्ति पठति तीतः पूर्वम् अकारः अस्ति सो पठन्ति इति शत्रन्तस्त्रीलिङ्गरूपं करोति तीतः पूर्वम् ओकारः अस्ति अतः अत्र शत्रन्तस्त्रीलिङ्गरूपे नकारः नास्ति कुर्वति पठन्ति कुर्वति इति रूपद्वयं भिन्नरूपं भवति किमर्थं नकारस्य आगमनेन एतत् शत्रन्तविषये But the form itself is dependent on the bahuvachanam, right? Like the pullingam. हा तस् अवगमनार्थं तादृशम् उच्यते निर्णयं कर्तुं सो द प्रथमा एकवचनरूपम् आफ् पुल्लिङ्ग इस् लैक् द बहुवचनरूपं पठन्ति तत्र पठन् पठन्तौ पठन्तः पठति पठतः पठन्ति इति अस्ति चेत् ति निष्कासयामः चेत् पठन् इति अस्ति अवगतं वा I didn't get you. What are you saying? 1 minute. I think there is some internet problem. I'm not able to open it. Are you able to see my screen? आं महोदय अस्तु एकनिमिषम् पठति इति अस्ति तस्य बहुवचनरूपं किं पठति पठतः पठन्ति so if we discard the ti we get patan so that is the roopam for the pullinga shatranta pullingasya roopam so pullingasya रूपे सर्वदा प्रथमा द्वितीयायां नकारः श्रूयते तत्र भेदः नास्ति पठन् कुर्वन् वाट् एवर् इट् इस् नकारः श्रूयते किन्तु स्त्रीलिङ्गविषये भेदः अस्ति कुत्रचित् नकारः अस्ति कुत्रचित् नकारः नास्ति तस्य निर्णयार्थं we take only the prathama ekavachanam No, that is fine. What I am asking is, so the strilinga roopam itself will depend on the bahuvachanam, right? Like, so we take patan and then add patanti, and then if the nakara is there, we make it as patanti, otherwise patati. I think there are many rules for that. I don't know where you found that, but I'm just asking. I don't know. Like, I also don't know this because no, strilinga roopam, how do we get it? Like from the dhatu, is it? patanti iti eva bhavati. No, some other patanti iti bhavati athava kurvati shrunoti or something shrunoti shrunvati but what you say is correct in a way because the roopam will be similar to the bahuvachana roopam so patanti iti asti chet it will be patanti karoti kurutah kurvanti so kurvati kurvan the roopam will be similar to the bahuvachana roopam that's what I'm asking. From where, how will the roopam, how do we get the roopam? Yeah, it will be similar to the bahuvachana roopam. Okay. We check based on the ekavachana roopam, but the roopam will be similar to the bahuvachana roopam. It will be the same with respect to shanach also. We'll see that today. For example, karoti kurutah kurvanti, so kurvati kurvan. It is not karoti karvan tadrisham nasti kalu karoti iti ekavachana roopam atra okarah asti we add the we make it similar to the kurvati kurvan kurvanti kurvan kurvati iti eva bhavati na tu karovan or karoti tadrisham na bhavati
So what you said is correct. It will be similar to the Bahuvachana Rupam, but we check the Ekavachana Rupam to find out whether to add a na or not. Mahoday, I did not get her question and what you asked. Her question is the derivation of the Shatranta Rupam. The Nakara's presence is determined based on Ekavachana. Kalu? Titah purvam kaha varnaha asti iti drishtva nakarasya yojanam athava nakara rahitaha va kurumaha. Kintu rupasya sadrishyam bahuvachanasya vishaye eva asti. Idanim udaharanam patanti iti asti kalu. So patan, patanti kalu iti bhavati. Then karoti, kurvanti kalu. We see titaha purvam o asti, so we make it kurvati. Pratipadi kurvan iti, it resembles kurvanti kalu. Kurvan is resembling the bahuvachanam and not the karoti. That is what she is asking. The similarity is with the bahuvachana rupam. Kurvanti iti asti, then kurvati. Tadrisham eva anyesham api bhavati. We have to check the ekavachanam, but the similarity will be, we make the word, we add the ti or whatever it is to the bahuvachana. Avagachati va? Mahoday. Pata plus anti. Kurva plus anti iti asti chet. Kurva we svikrutva, then we add the ti. We take this portion of the bahuvachana and then add whatever the left. Tadrisham atmanepadi dadubhyaha we add the shanach pratyaya. Shanach ityatra tatra shakarasya then chakarasya kim bhavati? Harsha Mahoday. It pratyayam bhavati. It ityukte kim? Tyajat aham tyajat tasya lopaha bhavati. It ityukte shakarasya chakarasya cha lopaha bhavati. So that is termed as it. In grammatically it is termed as it. Whenever they say it, then the When she said it, she became Lopa. Now it's showing Rita Mahodaya as post. Oh, I think whoever has logged in first, it takes automatically. Oh, Let her come back. सा उक्तवती अन्तर्जाले समस्या आसीत्. Shamitam, battery got disconnected. Shamitam. Should take a look. Mahodaya, Yeah, recording on asti va? I think so. Yeah. Just check it once. Yeah, I'll check. Thank you, Mahoday. I'm recording it here. So Vyakarane Keshanchana Varnanam Lopaha Bhavati. So we saw it in Maheshwara Sutras also. Achityukte ai un nakarasya lopaha bhavat. E vong tasyapi ing nakarasya lopaha bhavat. Tateva we call as it. So atrapi shakarasya chakarasya lopaha bhavati. It sanya bhavati. So ana iti bhagaha avasishyate. Ana iti eva avasishyate. Shanach pratyaya. So ana iti eva
भागः अवशिष्यते सो तेषा we add only the ana. So केषुचन स्थलेषु माना इति अस्ति, केषुचन स्थलेषु आना इति अस्ति. तत्र कथं निर्णेतव्यं? राजश्री महोदय. Mahodaya, I'm sorry, I didn't attend the class, so I didn't see the video. अस्तु चिन्ता नास्ति. अखिला महोदय भवती वदतु, भवती जानाति चेत् वदतु. अस्ति वा? विस्मृतवती महोदय. चिन्ता नास्ति. Because for exam all Sandhi rules. Can I try महोदय? वदतु चिन्ता नास्ति. ते पूर्वं यदि अकारः ह्रस्व अकारः अस्ति तो मानः भवति. ते पूर्वं कोऽपि अन्य स्वराः अस्ति चेत् आनः अस्ति भवति. अत्रापि तादृशमेव. तेतः पूर्वं ह्रस्व अकारः अस्ति चेत् किं भवति? वन्दते, वन्दते, वन्दमानः, वन्दमानः इति भवति. सो तेतः पूर्वम् अ अस्ति चेत् वन्दमानः मकारः श्रूयते. अत्र सर्वत्र भवति. एतत् निमित्तं स्त्रीलिङ्गविषये इति नास्ति. सर्वत्र पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे सर्वत्र आणः भवति वा मानः भवति वा इति निर्णेतव्यं चेत् अस्माभिः तेतः पूर्वं कः वर्णः अस्ति इति चिन्तनीयम्. इदानीं तेतः पूर्वं किमपि अन्यवर्णाः सन्ति चेत् भुङ्क्ते, तत्र ते एव नास्ति, तत्र इट्स् अ इर्रेग्युलर् वर्ब् खलु. अत्रापि पश्यन्तु, we have to make it derive it based on the बहुवचन. वन्दमानः इति एव भवति. वर्धते, वर्धमानः, वर्धते, वर्धेते, वर्धन्ते, वर्धमानः, कम्पते, कम्पेते, कम्पन्ते, कम्पमानः इति तादृशं भवति. इदानीं भुङ्क्ते इति अस्ति. तस्य रूपाणि का वक्तुमिच्छति? हर्षा महोदय वदति वा? भुज् धातोः आत्मनेपदीरूपं किम्? भुङ्क्ते, भुञ्जाते, भुञ्जते इति भवति. अत्र दिस् इस् अ स्पेशल् केटगरी. सो अत्र मानः नास्ति, आणः एव अस्ति. सो वी add the ana to the bahuvachana roopam. Go to the bahuvachana roopam. Take only the part before the pratyaya and add the ana. Bunjanaha, bunjanaha, bunjana, bunjanam iti bhavati. Ja iti agatavya खलु. nya cha iti likhितं maya. अत्र bunjate, bunjate, bunjate iti bhavati. So tetah purvam whatever part is remaining bunja iti svikritya ana iti kurumah chet bunjanah, bunjanah, bunjana, bunjanam iti रूपं भवति. सो प्रथमः नियमः शानच् आत्मनेपदिभ्यः भवति. तत्र कुत्र मकारः योजनीयः, कुत्र मकारः न योजनीयः इति एव प्रथमः नियमः. So this niyama is not only to Strilinga, it is to all. Bunjanaha, bunjana, bunjanam. Pullinge, Strilinge, Napumsakalinge. Whereas Vandamanaha, Vandamana, Vandamanam. Sarvatra makaraha shruyate, Trishulinge shopi. So how to decide that? Based on the, there are two niyamas. One is based on the Latlakarasya ekavachana roopam. Tetah purvam rasvakaraha asti chet manaha. Irregular words. अस्ति चेत् अत्र आणः. तदनन्तरं तनुते, तनुते, तन्वाते, तन्वते. अत्रापि तेतः पूर्वम् उकारः अस्ति. सो अत्र आणः. तनुते, तन्वाते, तन्वते इति अस्ति. सो अत्र तेतः पूर्वम् उकारः अस्ति. सो मानः नास्ति. मुक् आगमः न भवति. मकारस्य आगमः. मुक् इत्युक्ते मकारः. मकारस्य आगमः न भवति. सो आणः एव भागः अवशिष्यते. सो टेक् द तन्व, देन् तन्वानः, तन्वानः, तन्वाना, तन्वानम्
So here we should see the Bahuvachana Rupam. Bahuvachana Rupam. Even in, as Rajashri Modi told, the Rupam will have similarity with a Bahuvachana. Like Kurvan, Dadat. Dadati iti eva Bahuvachana Rupam kalu. Dadati. Dadati iti eva Bahuvachana Rupam. Dadat athava Dadati. The Rupam of the Shatanta form depends on the Bahuvachana Rupam. तादृशम् अत्रापि बहुवचन रूपं दृष्ट्वा तत्र प्रत्ययं निष्कासयित्वा आणः योजयामः चेत् रूपस्य रूपं प्राप्तुं शक्नुमः. This But is the Hrusvakara, sorry, the Hrusvakara should we should see it in the Ekavachanam. Ekavachanam. So check the Ekavachanam, then derive the form using the Bahuvachanam. That is a rule. so the Pratipadikam is Akaranta Shabda, is it? Akaranta in case of Pullinga, Napumsakalinga, and Strilinga Akaranta. It's very, very easy. Similar to Rama, Sita, and Vana. This Shana should be very easy once you know the rule where to add Makara and where not to add, then it is very easy. Then one more point is Natvam. Putra Trayamanaha iti bhavati. So Anaha, Manaha, etc. So in Tavyat and Aniyar, we had the possibility of Natvam more. Tadrisham atrapi Natvasya pradhanyam bhavati. So Kutrachit Manaha, Anaha bhavati, Kutrachit Na, Murdanya Nakaraha bhavati because of the Natvam. So Shanach is very simple. Once you know where to add Makara, then pay attention to the Natvam. Otherwise it is simpler, it is very easy, similar to Rama, Sita and Vanam. Kinchit abhyasam kurumaha. We should learn the Latlakara forms of many verbs are not familiar in Atmanepade because we don't use it often. Satyam. So it confuses us a lot. Satyam. Abhyasam asti. Abhyasaha kurumaha ched Shatrushanajanda Manchari Pustakam Swikurvatu. Page number 51. 41. 1 second. Okay. Please show one more example. For example, Labhate. How will we do? Labhate. Labhate, labhete. Labhante. Labhante. Iti bhavati. Tetaha purvam kim asti? Hrasvakarah. Hrasvakarah asti. So atra makaraha yojaniyaha va na yojaniyaha va? Yojaniyah. Yojaniyah. So atra inte purvam kim asti? Te purvam labha asti. Labha asti. So labha plus mana. Labhamana. Labhamanaha. Labhamana. Labhamanam. Can we say that we are going to add manaha into dhatu? Lab iti dhatu. So vanda also Labhamanaha iti na bhavati. Labhamanaha. So pratyayat purvam. So actually we cannot go deep into the prakriya. But this is a simple way to identify. Actually, if you say laba in simpler forms, it is same. Hello. Atrapi laba iti eva asti, atrapi laba eva asti. For the irregular forms, if you check the dhatu, it is useful. So because if you say vandamanaha, kampamanaha, whatever example, kampate, kampate, kampete, kampante. So kampa. So kampamanaha. No doubt. Then whatever dhatu, shankate, sahate, sahete, sahante. So atra sahamanaha. Atrapi sahate, sahante. Atrapi kleshaha na bhavati. Kutra kleshaha bhavati. Irregular verbs. Yatra bhungte, prayujyate, krinate, kurvate, kurute. Tadrisham irregular forms asti chet. Atra udaharanatam. Idanim krinate. Kim bhavati? We are not familiar with the form itself first. Krinite, krinati iti parasmaipati. Krinite, krinate, krinate iti bhavati. So atra krini iti asti kalu atra. Pradarshayami, then it becomes easy. Kri iti ubhayapati dhatu.
So it has both the forms. Krinati, Krinite, Krinate, Krinate iti bhavati. Hello? So if you add Krini and Anaha, Krini Anaha iti bhavati. So but it is an Ashuddham Rupam. We have to add the Ana to the Krina. ते अन्तिमं ते निष्कास्य यत् अस्ति तत् ततः परम् आन योजयतु. क्रीणाते, क्रीण प्लस आन, क्रीण, क्रीणानः इति भवति. अवगच्छति वा? तादृशम्. अखिल महोदय, isn't it क्रयान? क्रयानः वा? क्रयानः इति न भवति. Are you talking about कर्मणि शानच्? शानच्, yeah. इदानीं शानच् प्रति न गच्छतु. कर्मणि शानच्. इदानीं we are reading only the कर्तरि शानच्. कर्तरि शानच्. So how do we derive the forms of the kartari shanach? So in atmanepadi for krinati it is simple. We do it with parasmaipadi, so shatru will be easy. For atmanepadi the pratama ekavachanam is krinite, krinite, krinate, krinate. So check tetah purvam rasvakarah asti va nasti. So atra manaha na yojaniyah kevalam manaha. कुत्र योजनीयं? बहुवचन रूपं गच्छतु. ते निष्कासयन्तु. क्रीण, क्रीण पदम् आन इति योजयतु. क्रीणान इति प्रातिपदिकं. क्रीणानः, क्रीणाना, क्रीणानम् इति रूपम्. So in case of सुलभ धातुस् वन्द् तत्र क्लेशः एव नास्ति. We don't need to look for एकवचनम् or द्विवचनं. वन्दमानः straight away we get. तेतः पूर्वम् अ अस्ति. So मानः, वन्दमानः. So it is same in case of both. Vanda, Vanda. Vandamanaha. Kamp, Sahate. Atrapi Sulabam. Tetaha Purvam Akaraha asti. Sahamanaha. Sahamana, Sahamanam. Then Yachamanaha. Yachate. Yachate iti asti. So Yachamanaha, Yachamana, Yachamanam. Idanim. केषाञ्चन धातूनां चिनुते, चिनुते इति अस्ति. एतत् उभयपदी. सो अत्रापि रूपद्वयम् अस्ति. चिनुते, चिन्वाते, चिन्वते. आत्मनेपदिभ्यः तेतः पूर्वम् उकारः अस्ति, ह्रस्वाकारः नास्ति. सो मानः न योजनीयः, आनः एव. कुत्र योजनीयं? बहुवचनरूपं गच्छन्तु. चिन्व इति स्वीकृत्य चिन्वानः, चिन्वाना, चिन्वानम् इति भवति रूपम्. स्पष्टं वा? स्पष्टं महोदय, परन्तु इदानीं कुरुते. difficult to remember. Satyam. Even for all the, I made a note of all the dhatus and I've written it here. It is very confusing. These dhatus, this atmanepadi dhatus, except the normal ones, sagate, vandate, yadate, prayatate, all the others are difficult to remember. Write it in one place and keep seeing again and again. Even this kurute, I have been trying to memorize it since my pravesha and I'm not able to. I only remember the parasmaipadi forms and not the atmanepadi forms. Kurute, kurvate, kurvate. So tetah purvam ukaraha. So manaha na yojaniyah. Kurva, kurvanaha. Kurvanaha, kurvana, kurvanam. So the atmanepadi rupas are difficult, but you can easily catch the shanach form. That becomes very casual. Once you finish Malati, you'll be casual with the Shanach forms, but still the Atmanepadi Rupani Kleshakarani eva. Idanim kinchit abhyas kurmaha. Krupaya svikurvantu. Shatru pustakam svikurvantu. Page number 42. Oh, Mahoday, I don't have it with me. Chinta nasti. Aham vakshyami bhavati vadatu. Can I send a picture, Mahodaya? Krupaya preshayatu Mahodaya. Dhanyavadah. Can I send in WhatsApp? Yeah. Preshayatu. 42, 43 and 44. समयः अपि नास्ति. एतदेव वयं कर्तुं शक्नुमः. सो का आरम्भं करोति? अखिला भवती करोतु. रीता महोदय भवती आरम्भं करोतु. पृष्ठसङ्ख्या 42. 42. तत्र क्रीणीते
क्रीणीते क्रीण ई प्लस ते इत्यत्र तेतः पूर्वम् ईकारः अस्ति, ह्रस्व अकारः नास्ति, अतः मकारः मुक् न योजनीयः। क्रीणीते इत्यस्य शानचन्तं रूपं क्रीणानः इति। एवम् एव भुञ्जानः भुङ्क्ते, शयानः शेते, दधानः धत्ते इत्यादीनि अपि। Uttamam again, we'll do that as exercise. Go to the exercise number 1. Exercise number 1. Vandate. Vandate. So, Bahuvachana Rupam Uktva. Astu Mahoday, I will try. Rasvakarah asti va nasti va iti uktva, makarah yojaniyah va iti uktva, tadanantaram Rupani vadatu. Astu Mahoday. Kampate. Kampante. Rasvakarah. मानः इति योजनीयः। कंपमानः। कंपमानः, कंपमाना, कंपमानम् इति रूपत्रयम्। रूप कंपमाना स्त्रीलिंग, रमावत, कंपमानम, कंपमानम् फलवत, नपुंसकलिंगम्। नपुंसकलिंग। अधीते। अधीते न जानामि। अधीते अत्र धातुः पश्यन्तु ई धातुः एव। अत्र अधीते, अधीयाते, अधीयते इति रूपाणि। एकवारं वदतु। अधीते, अधीयाते, अधीयते। सो तेतः तेतः पूर्वं दीर्घ ईकारः अस्ति चेत् मानः न भवति, आनः इति योजनीयः। अधीयते बहुवचन रूपे अधीयते। तो तेतः पूर्वम् अधीय इति दृश्यते। अधीयानः। अधीयानः, अधीयाना, अधीयानम्। उत्तमम्। अधीयानम् उत्तमम्। प्रशान्त महोदय अस्ति वा? अस्तु, हर्षा महोदय अग्रिमम्। आम्। युध्यते। मम समीपे पुस्तकं नास्ति। युध्यते। युज्यते। युध्यते। ओके, युध्यते। सो युध्यते, युध्यते, युध्यन्ते। इट्स ह्रस्व अकार अस्ति, सो इट्स मानं योजनीयं। युध्यमानः, युध्यमाना, युध्यमानम्। युद्धेतः पूर्वम् अकारः, सो युध्यमानः, युध्यमाना, युध्यमानम्। अग्रिमं वर्धते। वर्धते, वर्धेते, वर्धन्ते। सो इट्स वर्धते, इट्स ह्रस्व अकारः अस्ति चेत् वर्धमानः मान योजनीयम्। वर्धमानः, वर्धमानः, वर्धमाना, वर्धमानम्। वर्धमानम् इति भवति। उत्तमम्। अग्रिमं लक्ष्मी महोदय। चिनुते। चिनुते ह्रस्व उकारः अस्ति। चिनुते, चिन्वाते, चिन्वन्ते। सो चिन्वानः, चिन्वते, चिनुते, चिन्वते, चिन्वाते, चिन्वते, चिन्वानः, चिन्वाना, चिन्वाणम्। तेतः पूर्वं ह्रस्वकारः नास्ति, सो आनः एव। सो चिन्व, चिन्वानः, चिन्व प्लस् आन, चिन्वानः, चिन्वाना, चिन्वानम्। अग्रिमम् आद्रियते। ते पूर्वं ह्रस्व आकारः अस्ति, तो ध्रियते, ध्रियेते, ध्रियन्ते। इति उपसर्गः। आध्रियमानः अत्र रूपे दृष्ट। आध्रियते इति एव रूपे अपि अस्ति। तो आध्रियते, आध्रियेते, आध्रियन्ते, आध्रियमानः, आध्रियमाना, आध्रियमानम्। आध्रियमानः, आध्रिय, द्रि इति नास्ति, आध्रियमानः। अत्र पश्यन्तु, अत्र माणः इति मूर्धन्यनकारः। किमर्थं? रेपः, रेपात् परं यकारः, मकारः।
नत्वस्य नियमान् मनसि स्थापयन्तु आद्रिय रेपात् परं I forgot the rule actually right now. So yam अस्ति चेत् भवति रेपस् नकारः नकारः भवति. सो आद्रियमाणः आद्रियमाणा आद्रियमाणम् इति भवति. अग्रिम सप्ताहे अहं नियमान् वक्ष्यामि. नत्वस्य पुनरावर्तनमपि कुर्मः. अग्रिमं कस्याः राजश्री महोदय म्रियते. म्रियते म्रियेते म्रियन्ते is it? आम्. सो तेतः पूर्वम् अकारः अस्ति. अकारः अस्ति तो मानः भवति. म्रियन्ते म्रियमाणः म्रियमाणा म्रियमाणम्. म्रियमाणः म्रियमाणा म्रियमाणम् अत्रापि नत्वम्. ओ माणः माणः इति भवति. म्रियमाणः. अग्रिमं भुङ्क्ते. भुङ्क्ते अत्र उभयपदी. सो भुनक्ति इति लट्लकारस्य परस्मैपदिरूपं. भुङ्क्ते इति आत्मनेपदरूपं. भुङ्क्ते भुञ्जाते भुञ्जते. वदतु महोदय. भुङ्क्ते तेतः पूर्वम् अकारः नास्ति. तर्हि आनः भवति. आनः योजयति. तो भुञ्जते भुञ्जानः भुञ्जानः भुञ्जाना भुञ्जानम्. भुञ्जानम् उत्तमम्. अग्रिमम् अखिला महोदय. महोदय युङ्क्ते. प्रयुङ्क्ते प्रयुङ्क्ते प्रयाते वा? प्रयुङ्क्ते प्रयुञ्जाते प्रयुञ्जते इति रूपम्. ओ प्र इति उपसर्ग. ओके. उपसर्गः. प्रयुङ्क्ते प्रयुञ्जाते प्रयुञ्जते. It is an irregular word. Rather than telling tetah purvam, it's a irregular. Yeah, so we only add anah. So it will be yunjanah. Prayunjanah. Prayunjanah. Prayunjanah, prayunjana, prayunjanam iti bhavati. Prayunjanah, prayunjana, prayunjanam. Uttamam. Kurute, kurute, kurvate, kurvate. Kurute, kurvate, kurvate. Kurvate. Again irregular, so we add atra tetah purvam ukarah. Ukarah. So we only add anah. So kurva will take and kurvanah. Kurvanah, kurvana, kurvanam. अत्रापि रेपः अस्ति. सो कुर्वाणः मूर्धन्यकारः भवति. ओके ओके. कुर्वाणः कुर्वाणा कुर्वाणम् इति भवति. अत्र कुर्वन् कुर्वति इति स्त्रीलिङ्गे शतन्तरूपे. कुर्वाणः कुर्वाणा इति शानच् रूपाणि. मधुमती महोदय अस्ति वा? आं महोदय. तनुते. तनुते तन्वाते तन्वन्ते तन्वते. तन्वते तनुते तन्वाते तन्वते. तेत पूर्व उकारः अस्ति. अकारः नास्ति. अतः आनः योजनीयम्. तन्वानः तन्वाना तन्वानम्. तन्वानः तन्वाना तन्वानम्. अग्रिमं क्रीणीते. क्रीणीते क्रीणीते. just say क्रीणीते क्रीणाते क्रीणते. क्रीणते. पीतः पूर्वम् ईकारः दीर्घ ईकारः अस्ति. अतः आनः भवति. क्रीणाना क्रीणानः क्रीणाना क्रीणानम्. क्रीणानः क्रीणाना क्रीणानम् इति भवति. अत्र अन्तिमे मूर्धन्यः नास्ति.
किमर्थम् इत्युक्ते रेपात् अनन्तरं नकारः एव अस्ति। सो स्वराः तदनन्तरं य पवर्गः अथवा य-वर्गः अस्ति इति चिन्तयामि। सम्पूर्णं नत्वं न इदानीं स्मरामि, अग्रिमकक्षायां वक्ष्यामि तस्य रूपाणि। इदानीं रीता महोदय, गृह्णाति तदपि उभयपदी। गृह्णाति गृह्णीते, गृह्णाते, गृह्णते। So irregular verb अस्ति, अतः बहुवचने आनः इति योजयामः। गृह्णानः, गृह्णानः, गृह्णाना, गृह्णानम्। उत्तमं। गृह्णानः, गृह्णाना, गृह्णानम्। अग्रिमं जानीते, एतदपि उभयपदी। जानीते, जानाते, जानते, जानीते। ईकारः अस्ति चेत् इर्रेगुलर् वर्ब्, बहुवचने आनः इति योजनीयः। जानानः, जानानः, जानाना, जानानम्। उत्तमं। प्रार्थयते, भवती एव करोतु। अर्थयते। रूपाणि कथं चलन्ति? प्र इति उपसर्गं। प्रार्थयते, प्रार्थयते, प्रार्थयेते, प्रार्थयन्ते, यते। अतः मानः इति योजनीयः। अर्थया तेतः पूर्वम् प्रार्थयमानः, प्रार्थयमानः। ओ प्रार्थयमानः, प्रार्थयमानः, प्रार्थयमाना, प्रार्थयमानम् इति भवति। उत्तमम्। अग्रिमं हर्षा महोदय, अग्रिमं अभ्यासं करोतु कृपया। मम समीपे पुस्तकं नास्ति महोदय। एवं वा? अखिला महोदय, सा न प्रेषितवती इति मैं प्रेषितवती महोदय। तद् पश्यतु, ततः परम् आगमिष्यामि। लक्ष्मी महोदय। आम् महोदय। सः ऐश्वर्यं प्राप्तवान्, वर्धते, वर्धमानः सः ऐश्वर्यं प्राप्तवान्। वन्दमानः, वन्द इति धातु, वन्दमानः। वन्दमानः सः वरं प्राप्तवान्। उत्तमम्। अग्रिमं क्रीणीते, सा धनं स्मृतवती। So it has to be स्त्रीलिङ्ग। क्रीणीते, क्रीणानः, क्रीणाना, क्रीणाना सा धनं स्मृतवती। उत्तमम्। अग्रिमम् अहमपि करोमि। भवती एव करोतु। अतिथिः तृप्तिं प्रकटितवान्, भुङ्क्ते। सो भुज् धातु, भुञ्जानः, भुञ्जानः अतिथिः तृप्तिं प्रकटितवान्। भुञ्जानः अतिथिः तृप्तिं प्रकटितवान्। उत्तमम्। अग्रिमं राजश्री महोदय। नक्षत्रं भूमौ पतितं प्रकाशते। प्रकाशते, प्रकाशन्ते, प्रकाशमानः, प्रकाशमानं नक्षत्रं भूमौ पतितम्। उत्तमं। प्रकाशमानं नक्षत्रं भूमौ पतितम्। अग्रिमं to be nakara, is it? न प्रकाशमानं। मानः क्ष क वर्गः अस्ति चेत् अपि भवति। रेपात् अनन्तरं श अस्ति, क वर्गः अस्ति, म प वर्गः अपि अस्ति, अतः भवति। प्रकाशमानं, प्रकाशमानः नत्वं भवति। प्रकाशमानं नक्षत्रं भूमौ पतितं। प्रकाश न एकनिमिषं।
Prakashamanah. Because if शकारः the नास्ति It feels if the nakarah. sha I was looking at the parikshate and was telling no अत्र न भवति प्रकाश एकनिमिषं the sha will not have. Prakashamanam it feels. प्रकाश इत्येव अस्ति खलु Na. Mm. श इति अस्ति अतः न भवति प्रकाशमानः एव प्रकाशमानः Okay. तत्र रेपात् अनन्तरं श इति न भवति क्ष श अस्ति चेत् भवति Astu. हा। परीक्षते परीक्षते परीक्षन्ते अकारः अस्ति तो मानः परीक्षमाणः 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 अध्यापकः परीक्षमाणः अत्र नत्वं भवति हाँ श परीक्षमाणः इति अस्ति परीक्षमाणः अध्यापकः सन्तोषं प्राप्तवान् उत्तमम् अग्रिमं शेते शयाते शयते is it शेते शयाते शेरते शेते शयाते शयाते शेरते इति भवति शेते शयाते शेरते शेरते oh but the rupam is totally it will be shayanah shayana shayanam this is a irregular verb अत्र एतत् नियमः अपि न भवति खलु शेते शयाते शेरते शयानः शयाना शयानम् इति भवति oh so it won't be shera it न won't be sherana it will be shayanah न शयानः इति एव रूपम् अत्र can you show it once again shayanah शयानः नत्वं न भवति शयानः शयाना शयानम् so shayana balika स्वप्नं दृष्टवती शयाना बालिका स्वप्नं दृष्टवती इदानीं अखिला महोदय आं महोदय dash कन्या मौनम् आश्रितवती लज्जते लज्जते लज्जेते लज्जन्ते कन्या लज्जमानः so लज्जमाना कन्या मौनम् आश्रितवती लज्जमाना कन्या अग्रिमं one second dash सैनिकः शत्रुं प्रहृतवान् युध्यते युध्यते युध्येते युध्यन्ते युध्यमानः सैनिकः शत्रुं प्रहृतवान् युध्यमानः सैनिकः उत्तमम् अग्रिमं dash चोरः आक्रक्षकैः गृहीतः पलायते पलायेते पलायन्ते so पलायमानः चोरः आरक्षकैः गृहीतः पलायमानः इदानीं हर्षा महोदय अस्ति वा आं महोदय वदतु दशमं वाक्यम् आम् फलं बालकः गृहीतवान् लम्बते सो लम्बमान सो लम्बमानं फलं बालकः गृहीतवान् लम्बमाणं फलम् उत्तमम् अग्रिमं कण्टकं स अपनीतवान् बाधते बाध्यते बाध्यन्ते बाधते So बाधेते it's बाधन्ते बाधते बाधेते बाधन्ते okay so it's बाधमान so बाधमानः बाधमाना बाधमानं so बाधमानं कण्टकं सः अपनीतवान् उत्तमम् अग्रिमं सहते सा कष्टेन जीवति सहते सहेते सहन्ते so it's सहमान सहमानः सहमाना
सहमानं. So सहमाना सा कष्टेन जीवति. उत्तमम्. इदानीं प्रीता महोदय. शोभते नूतन वस्त्रेण पुत्री गर्वेण गृहे संचरति. शोभते शोभेते शोभन्ते शोभमाना पुत्री गर्वेण गृहे संचरति. अग्रिम. तेतः पूर्वं शोभते अकारः अस्ति, ह्रस्वकारः, अतः मानः योजनीय. शोभमाना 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 पुत्री गर्वेण गृहे संचरति. अग्रिमं. विक्रीणीते क्रीणीते क्रीणाते क्रीणते. क्रीणते. सो क्रीणीते आनः योजनीयः. विक्रीणानः शाकविक्रयिका. विक्रीणानः. अत्र विक्रयिका इति स्त्रीलिङ्गे अस्ति. ओके. सो विक्रीणाना विक्रीणाना शाकविक्रयिका तत्र गता. अग्रिमं. मोदन्ते मोदते मोदेते मोदन्ते. सो मानः योजनीय. मोदमानाः क्रीडितुं गतवन्तः बालकाः. मोदमानाः इति प्रथमा बहुवचनं. मोदमानाः बालकाः क्रीडितुं गतवन्तः. धन्यवादः महोदय. मधुमती महोदय अस्ति वा? आं महोदय. वदतु. वृक्षाः नितरां दुर्बलाः सन्ति. कम्पते. कम्पमानाः वृक्षाः नितरां दुर्बलाः सन्ति. उत्तमं. कम्पमानाः. अग्रिमं. याचन्ते भिक्षुकाः दैन्यं प्रदर्शयन्ति. याचन्ते. सो याचमानाः भिक्षुकाः दैन्यं प्रदर्शयन्ति. उत्तमम्. अग्रिमं. भवन्तः हानिं प्राप्नुवन्ति. त्वरन्ते. त्वरमानाः भवन्तः हानिं प्राप्नुवन्ति. उत्तमम्. इदानीं लक्ष्मी महोदय अग्रिमं करोतु. जनाः फलं प्राप्नुवन्ति. प्रयतन्ते. प्रयते प्रयते प्रयतते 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 प्रयतेते प्रयतन्ते. सो ह्रस्वाकारः. प्रयतमानाः जनाः फलं प्राप्नुवन्ति. वानराः कीच् कुर्वन्ति. उत्प्लवन्ते. सो उत्प्लवमानाः वानराः कीच् कुर्वन्ति. उत्तमम्. अत्र त्वरन्ते अत्र मूर्धन्यनकारः वा साधारणनकारः वा? त्वरन्ते मूर्धन्यनकारः. त्वरमानः इति मूर्धन्यनकारः भवति अत्र. उत्तमम्. अस्तु. वयम् अग्रे अपि अग्रिमकक्षायामपि कृपया एतत् पुस्तकं स्वीकुर्वन्तु. वयं कुर्मः. पुनः एकवारम् अभ्यासं कृत्वा तदनन्तरम् अग्रे गच्छामः. किमपि प्रश्नाः सन्ति चेत् पृच्छन्तु. Akila Mahodaya, did you call me during the class sometime when I was not there today? Today I saw you. I think I saw you after maybe half an hour before the end, like 9 o'clock I would have seen you. After that only I called you once or twice. That's all. No, I came 10 minutes late. Chennai is bad.
I Yeah. mean, we don't have connections also. It's absolutely bad. So अस्तु, I एकनिमिषं kind of recording lost the चलति। network. ओ एवं वा, अस्तु, चिन्ता नास्ति। Okay, we'll finish the class. Any doubts there? महोदय बहिः कृतः। हा, बहिः कृतः तत्र किमपि वयं दृष्टवन्तः खलु, कर्कषव्यञ्जनं विसर्गात् परं कर्कषव्यञ्जनम् अस्ति चेत् it is sakaradesha. Generally it is sakaradesha. If it is followed by ka, kha and pa, pa, jihvamuli and upatmaniyah respectively. But in some cases like bahishkrutam, dushkrutam इत्यादिषु स्पेसिफिक् सूत्रम् अस्ति, तत् कारणेन अत्र सकारादेशः एव भवति, तदपि सकारस्य षकारः भवति। किमर्थम् इति अस्मिन् स्तरे वयम् अवगन्तुं न शक्नुमः, सूत्रदृष्ट्या एव वयम् अवगन्तुं शक्नुमः। So in book, in Sandhi book itself, in the page number I mentioned, no, there the rules are given there. They are exceptions. इदानीम् exceptions इति स्वीकुर्वन्तु। पुरस्कृतः इति एव भवति, पुरस्कारः इति वयं जानीमः। पुरः कृतः तत्रापि सन्धिः भवति, तत्र जिह्वामूल्यः न भवति, सकारादेशः एव भवति। Whereas in case of नमस्कारः, all three are allowed. नमःकारः, नमस्कारः, नाक्कारः इति त्रिधा अपि भवितुम् अर्हति। सन्धि पुस्तकं पश्यामः चेत् अवगच्छन्ति। So they are certain exceptions, that's all. अस्तु महोदय, धन्यवादः। अस्तु, समापयामः। लक्ष्मी महोदय, कृपया शान्तिमन्त्रं वदतु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मां कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्। धन्यवादाः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः।